अथ 90तमः सर्गः। भरद्वाजाश्रमम् गत्वा क्रोशादेव नरर्षभः जनम् सर्वमवस्थाप्य जगामसह मन्त्रिभिः। पद्भ्यामेव तु धर्मज्ञो न्यस्तशस्त्रपरिच्छदः वसानो वाससी क्षौमे पुरोधाय पुरोहितम्। ततः सन्दर्शने तस्य भरद्वाजस्य राघवः मन्त्रिणस्तानवस्थाप्य जगामानुपुरोहितम्। वसिष्ठमथ दृष्ट्वैव भरद्वाजो महातपाः सञ्चचालासनात्तूर्णम् शिष्यानर्घ्यमिति ब्रुवन् समागम्य वसिष्ठेन भरतेनाभिवादितः। अबुध्यत महातेजाः सुतम् दशरथस्य तम् ताभ्यामर्घ्यम् च पाद्यम् च दत्त्वा पश्चात्फलानि च आनुपूर्व्याच्च धर्मज्ञः पप्रच्छ कुशलम् कुले। अयोध्यायाम् बले कोशे मित्रेष्वपि च मन्त्रिषु जानम् दशरथम् वृत्तम् न राजानमुदाहरत्। वसिष्ठो भरतश्चैनम् पप्रच्छतुरनामयम् शरीरेऽग्निषु शिष्येषु वृक्षेषु मृगपक्षिषु तथेति तत्प्रतिज्ञाय भरद्वाजो महायशाः भरतम् प्रत्युवाचेदम् राघव स्नेहबन्धनात्। किमिहागमने कार्यम् तव राज्यम् प्रशासतः एतदाचक्ष्व सर्वम् मे न हि मे शुध्यते मनः। सुषुवेयममित्रघ्नम् कौसल्यानन्दवर्धनम् भ्रात्रा सहसभार्यो यश्चिरम् प्रव्राजितो वनम् नियुक्तस्त्रीनिमित्तेन पित्रा योऽसौ महायशाः वनवासी भवेतीह समाः किल 14। कच्चिन्न तस्या पापस्य पापम् कर्तुमिहेच्छसि अकण्टकम् भोक्तुमनाराज्यम् तस्यानुजस्य च। एवमुक्तो भरद्वाजम् भरतः प्रत्युवाचः पर्यशृणय नो दुःखाद्वाचा संसज्जमानया। हतोऽस्मि यदि मामेवम् भगवानपि मन्यते मत्तो न दोषमाशङ्के मैवम् मामनुषाधिः। न चैतदिष्टम् माता मे यदवोचन्मदन्तरे नाहमेतेन तुष्टश्च न तद्वचनमाददे। अहम् तु तम् नरव्याघ्रमुपयातः प्रसादकः प्रतिनेतुमयोध्यायाम् पादौ चास्याभिवन्दितुम्। तम् मामेवम् गतम् मत्वा प्रसादम् कर्तुमर्हसि। शंस मे भगवन् रामः क्व सम्प्रति महीपतिः। वसिष्ठादिभिरृत्विग्भिर्याचितो भगवांस्ततः उवाच तम् भरद्वाजः प्रसादाद्भरतम् वचः त्वय्येतत्पुरुषव्याघ्रयुक्तम् राघववंशजे गुरुवृत्तिर्दमश्चैव साधूनाम् चानुयायिता। जाने चैतन्मनस्थम् ते दृढीकरणमस्त्विति अपृच्छन् त्वाम् तवात्यर्थम् कीर्तिम् समभिवर्धयन्। जाने न रामम् धर्मज्ञम् ससीतम् सह लक्ष्मणम् अयम् वसति ते भ्राता चित्रकूटे महागिरौ। श्वस्तु गन्तासि तम् देशम् वसाद्य सह मन्त्रिभिः। एतम् मे कुरु सुप्राज्ञ कामम् कामार्थकोविद। ततस्तथेत्येवमुदारदर्शनः प्रतीतरूपो भरतो ब्रवीद्वचः। चकार बुद्धिम् च तदाश्रमे तदा निशानिवासाय नराधिपात्मजः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 90तमः सर्गः।